श्रीमत्यै गोदायै नमः श्रीमते रामानुजाय नमः श्रीमते निगमान्तमहादेशिकाय नमः श्रीमते श्रीरङ्गरामानुजमहादेशिकाय नमः श्रीमते श्रीवराहमहादेशिकाय नमः श्रीमते श्रीपद्मनाभगुरवे नमः श्रीमते श्रीमुकुन्दगुरवे नमः अस्मद्गुरुपरम्पराये नमः श्रीविष्णुचित्त कुलनन्दनकल्पवल्लीं श्रीरङ्गराजहरिचन्दनयोगदृश्यां साक्षात् क्षमां करुणया कमलामिवान्यां गोदामनन्यशरणं प्रपद्ये अनन्यशरणशरणमहं प्रपद्ये शरणमहं प्रपद्ये। नमस्सर्वेभ्यः नमस्सभायै। अद्य तृपावै प्रबन्धस्य तृतीयपद्यस्य अर्थम् अनुभवामः। ओङ्गि ओलहळन्द इति पद्यम् आद्येन पद्येन परवासुदेवं स्तुत्वा स एव परमात्मा स एव मोक्षप्रदः स एव उपासितव्यः इति सर्वमपि अस्माकं कृते बोधयित्वा द्वितीयेन पद्येन भगवन्तं प्राप्तुं भगवन्तं दर्शयितुं किमपि व्रतं व्याजरूपेण तस्य अनुष्ठानं कर्तुं गोदादेवी सखीनां कृते किं किं कर्तव्यं किं न कर्तव्यम् अस्माभिः व्रतस्य कृते इति उक्त्वा क्षीराब्धिनाथं व्यूहवासुदेवम् अपि स्तुत्वा इदानीं तृतीयेन पद्येन विभवमूर्तिं वामनरूपिणं स्तौति। भगवान् तावत् कर्मवश्यान् जीवात्मनः दृष्ट्वा तेषां दुःस्थितिं दृष्ट्वा कष्टमनुभवति दुःखी भवति तेषां कष्टमपाकर्तुं ज्ञानं प्रदातुं भक्तान् रक्षितुं भागवतान् पोषयितुं यथा समयं यथावकाशं अवतारं करोति। यद्रूपम् अपेक्षते तदेव रूपं स्वीकृत्य अवतरति। भूभार इति हि वदन्ति भाष्यकरः गीताभाष्यस्य उपोद्घात वेलायाम् एवं वदति भूभारम् अपाकर्तुं भगवान् इच्छति इति। तस्य अवतारेषु वामनरूपं चिनोति गोदादेवी। तद्रूपमेव वामनमेव सङ्कीर्तनं करोति अस्मिन् पद्ये। ये ये अनुमतिं दत्तवन्तः व्रताचरणाय तेषां कृते समृद्धिः स्यात् सुभिक्षं स्यात् इति हि प्रार्थयति। वृष्टिर्भवतु सा च वृष्टिः अक्लेशा भवतु न कोऽपि दुःखभाग् भवेत् वृष्ट्या अतिवृष्ट्या तथा वृष्टिर्भवति चेत् सर्वत्र सस्यानि समृद्धरूपेण जायन्ते। यदा क्षेत्रकार्याणि सम्यक् प्रवर्तन्ते तथा तदा
गावः अपि धेनवः अपि पुष्टिं सम्यक् प्राप्य अधिकतया क्षीरं वितरन्ति इति भावः। ये त्रीणि च समृद्धेः लिङ्गानि भवन्ति इदानीं पद्यं तावत् विज्ञापयामि। ओंगि उलहलंद उत्तमन पेरपाड़ी नांगल नंपावेक साट्री नीराडी नाल तींगिंदी नाडेल्लाम तिंगल मुम्मारी पेदु ओंगु पेरुम सेन्नल ऊड़ कयलुगल ओंगु वले पोदिल पोरिवंड कन्पड़ुप्प तेंगादे बुक्किरंदु सीर्त मुले पत्री वांग कुडं निरेक्कुं वल्लल पेरुम पसुक्कल நீங்காத செல்வம் இறைந்தேலோ நம்பாவாய் ஓங்கி உலகளந்த உத்தமன் பேர்பாடி நாங்கள் நம் பாவைக்கு சாற்றி நீராடினால் தீங்கின்றி நாடெல்லாம் திங்கள் மும்மாறி பெய்து ஓங்கு பெறும் செந்தல் ஊடு கையலுகல பூங்குவாளைப் போதில் பொறிவண்டு கண்படுப்ப தேங்காதே புக்கிருந்து சீர்த்த முளைப்பற்றி வாங்க குடம் நிறைக்கும் வள்ளல் பெரும்பசுக்கள் நீங்காத செல்வம் நிறைந்தேலோ நம்பாவாய் अनेन पद्येन त्रयाणामपि रक्षणं कर्तव्यम् इत्यपि भाति। उत्तमन् पेर्पाडि नामसङ्कीर्तनं नामसङ्कीर्तनस्य आदौ भवति वेदपठनं वेदपारायणं तर्हि वेदसंरक्षणं तीङ्गिन् नाडेल्लां तिङ्गल् मुम्मारि पेदु ओङ्गुपेरुं सन्नल् ऊडु कयलुगल भूसंरक्षणं सूच्यते। अनन्तरं कुडं निरेक्कं वल्लल् पेरुम्बसुक्कल् गोसंरक्षणम् इत्यपि सूचितं भवति इति भाति। अस्तु, ओङ्गि उलहलन्द उत्तमन् पेर्पाडि प्रतिपदार्थं पश्यामः। ओङ्गि यदा महाबलिः भगवतः तीर्थं जलं जलस्य दानस्य कृते जलं ददाति कमण्डलेन कमण्डलात् झटिति भगवान् वामनरूपं त्यक्त्वा बृहद्रूपं स्वीकरोति। किमर्थं भगवान् वामनरूपं चितवान् वदन्ति केचन आचार्याः, इन्द्रस्य दुःखं दृष्ट्वा भगवान् आत्मानं सङ्कुचितवान् इति। अनन्तरं यदा महाबलिः वरं दास्यामि यत्किमपि पृच्छतु तत् तस्य दानं करोमि इति उक्तवान् सन्तोषेण बृहद्रूपं स्वीकृतवान् इति अनुभवन्ति ते। ओङ्गि आकाशमपि उल्लङ्घनं कृत्वा वर्धमानः वर्धमानं यत् रूपम् ओङ्गि किमर्थम् ओङ्गि किमर्थं वर्धितवान् उलग् आलन्द् सर्वानपि लोकान् मापितुम् अनुभवन्ति श्रीनिगमान्तमहादेशिकाः तस्य त्रिविक्रमस्य रूपम्। एवं तेषां देहलीशस्तुति इति स्तुत्यां भक्तप्रिय त्वयि तथा परिवर्धमाने मुक्तावितान विततिस्तव पूर्वमासीत् हारावलिः परमथो रशनाकलापः तारागणस्तदनुमौक्तिकनूपुरश्रीः। अस्माभिः कल्पनं करणीयं, मनसि एवं कल्पनं करणीयं, भगवतः रूपं वर्धमानं भवति, त्वयि तथा परिवर्धमाने, हे भगवान् हे भगवन् हे वामन त्वं परिवर्धमानः असि, तदा किं जातं?
मुक्ता वितान विततिस्तव पूर्वमासीत। भूमेः उपरि नक्षत्रमण्डलानि वर्तन्ते खलु, नक्षत्राणि तावत् मुक्ताकाराः इति कल्पना। कम्बले यदा मुक्ताकृतयः अपि सन्ति तद्वत् आकाशः नक्षत्रैः अलङ्कृतं भूत्वा वर्तते, तत् वितानं जातं। वितानमिव भगवतः मूर्तेः उपरि वितानमिव वर्तते आकाशः। भगवान् इदानीम् ततोपि वर्धते। तर्हि स एव नक्षत्रमण्डलं तत् वर्धमानस्य भगवतः हारावलिः इव भाति। तस्य ग्रीवायाम् इदानीं तदेव नक्षत्रमण्डलं हारावलिः इव भाति। अनन्तरं ततोपि इतोपि वर्धते वर्धमानः भगवान्। तर्हि स च नक्षत्रयुक्त आकाशमण्डलं तावत् इदानीं तारागणः भगवतः नूपुरश्रीः इव भाति। तदा वर्धितवान् भगवान् इति भावः। उलगलन्द उत्तमन् पेर्पाडि, उत्तमः पुरुषोत्तमः। किन्तु उत्तमपदस्य स्वारस्यं वर्तते, कः उत्तमः? मनुष्याणां त्रिविधाः भवन्ति, उत्तमः, अधमाधमः इति वक्तुं शक्यते, अथवा उत्तमः, मध्यमः, अधमः इति स्वीकरिष्यामः। अथवा चत्वारः विद्यन्ते, उत्तमः, मध्यमः, अधमः, अधमाधमः इति। अधमाधमः एवं चिन्तयति, अन्यः नश्येत्, अन्यः नष्टं प्राप्नोत् इति सः चिन्तयति, सः अधमाधमः। अधमः तावत् एवं वक्तव्यम्, अधमाधमः तावत् अहं नष्टस्यां, किन्तु अन्यः अपि नष्टः भवेदिति। तस्य नाशनं भवितव्यं, तदर्थम् अहं नष्टस्याम्। अधमः एवं चिन्तयति, मम नाशनं न भवेत् किन्तु परस्य नाशनं भवेदिति। मध्यमः एवं चिन्तयति, ममापि नाशो न भवेत्, परस्यापि नाशः न भवेदिति। किन्तु उत्तमः तावत् एवं खलु चिन्तयति, अहं नष्टस्यां किन्तु परस्य श्रेष्ठ्यं भवेत् इति हि चिन्तयति उत्तमः। भगवान् किं कृतवान्? आत्मानं लघुरूपिणं कृतवान्। किमर्थम्? इन्द्रस्य साहाय्यं कर्तुम्। इन्द्रस्य सम्पदः सर्वाः अपि अपहृतवन्तः असुराः। अत एव भगवान् दुःखी भूत्वा उपेन्द्र अथवा वामन अवतारं कृत्वा पुनः ताः सर्वापि सम्पदः देवानां कृते पुनः आनीतवान्। अतः सः उत्तमः। अपि च वामनावतारे युद्धं न कृतवान्, किमपि न कमपि मारितवान्। अत एव वामनावतारं स्वीकृतवती उत्तमशब्देन प्रशंसति गोदादि। तं च उत्तमपुरुषं पेर् नाङ्गल् पाडि। तस्य नामानि वयं स्तुवामः, संकीर्तनं कुर्मः। नं पावैक्कि सात्रि नीराडिनाल्, नामसङ्कीर्तनं कृत्वा ऋतस्य कृते
संकल्पादीन सम्यक विधाय स्नानम कुर्मश्चेत् நாடெல்லாம் தீங்கின்றி திங்கள் மும்மாறி பெய்து சர்வத்திர எத்திர வயம் வர்த்தாமகே தத்திர சர்வத்திர திரிவாரம் விருஷ்டிர் ஜாயேத ந கோபி க்ளேஷம் அனுபவேத் ததா விருஷ்டிர் பவிதவ்யா எதி பவதி சேத் அதுவா விருஷ்டேஹ பவரானந்தரம் ஓங்கு பெரும் சண்டல் ஊடு கயலுகல சசியானி சம்வர்தித்தானி பவந்தி சர்வத்ர ஜலசம்ருத்தானி பவந்தி க்ஷேத்ராணி சசியானாம் மத்தியே கயல் இத்தியாக்கிய மீனாக மீன விசேஷாக தேச்ச ஸ்தூலினக சந்தி சசியானாம் மத்தியே தே பகு சந்தோஷேன பிரமந்தி இதி பாவ கயல் உகல பொறி வண்டு கண்படுப்ப பிரமராக சுந்தர பிரமராக தத்ர தே நித்ராம் குருவந்தி கண்படுப்ப ஏவம் சதி புக்கு தேங்காதே இருந்து சீர்த்த முளை பற்றி வாங்க வள்ளல் பெரும் பசுக்கள் தேனவக சந்தி தாபிய க்ஷீரம் தோக்தும் தஸ்ய தாஹ அதவா தாசாம் தோஹன காரியம் கர்த்தும் यदा प्रवर्तन्ते जनाः क्लेशं विना अथवा श्रमं विना स्वयमेव ताः धेनवः वळ्ळल् इति हि प्रशंसन्ति प्रशंसति वदादेवी वळ्ळल् इत्युक्ते उदाराः स्वयमेव क्षीरं वितरन्ति इति भावः बहुभिः कलशैः क्षीरं पूरयित्वा स्वीकृत्य एतत् सर्वं समृद्धेः लिङ्गानि भवन्ति लिङ्गाद सर्वं निरन्तरं भावय तावत् तादृशं समृद्धिर् तादृशी समृद्धिः सर्वत्र भवेत् इति हि प्रार्थनायाः भावः குடம் நிறைக்கும் வள்ளல் பெரும்பசுக்கள் நீங்காத செல்வம் நிறைந்து ஏலும் அரும்பாவாய் அக்ஷயம் பவேத்து சுபிக்ஷம் இதுஹி பிரார்த்தனா ஸ்வாபதேச விசேஷம் கிஞ்சித் திருஷ்வா ஐதிஹ்ய விசேஷம் அப்படி கிஞ்சித் பசியாமஹ பகவான் பூர்வோக்த ரீத்தியா यद्यपि श्रीवैकुण्ठे सः आस्ते पूर्णतया विद्यते तथापि लोकस्थलोकान् दृष्ट्वा तेषां कष्टं दुःखं दृष्ट्वा सोऽपि दुःखितः दुःखी भवति अत एव अवतारादीन् स्वीकृत्य अत्र स्वयम् आगत्य भक्तानां रक्षणं भागवतानां पोषणं च மனுஷ்யானாம் துக்கம் அபஹரதி ஹரதி தாதிஷஹ பகவதஹ அனுபவம் எதி பிராப்ஸ்யாமஹ தரிஹி மும்மாரி இத்யத்ர மும்மாரி த்ரிவாரம் விருஷ்டிர் பவதி கலு அத்ர மும்மாரி பாகவதானாம் கிருதே த்ரேதா ஏவம் பவதி भगवतः एव अहं शेषभूतः न अन्यस्य कस्यापि भगवन्तम् एव शरणं यामि नैव अन्यं कमपि भगवतः मोक्षमेव याचे न किमपि अन्यत् फलम् इति हि मुम्मारि भागवतानां विषये इति हि वयम् अस्माभिः स्मर्तव्यम्
भगवत संबंधः यदा प्राप्तः तदा भागवतः पद्यस्थ मीनवत् कयल् तद्वत् बहु संतुष्टाः सन्ति। यथा आयुर् महाभागाः तेषां प्रबन्धेषु वदन्ति तुळ्ळल् इति भगवन्नाम संकीर्तनं तत् करणसमये तुळ्ळि महिन्द् उद्गच्छन्ति धावन्ति नृत्यं कुर्वन्ति इति भावः। अत एव अस्माभिः भागवतेषु भागवतैः सह एव वर्तितव्यम् इति भावः। अनन्तरम् ऐतिह्यविशेषे भट्टर्महाभागाः कुरतैवार् आचार्याणां पुत्रभूताः भट्टार्याः पराशरभट्टार्याः ते एवम् उक्तवन्तः कालक्षेपसमये यद्यपि भगवान् श्रीवैकुण्ठे आस्ते तथापि संसारिणां दुःखं दृष्ट्वा तस्य हृदये क्लेशः वर्तते, सः खिन्नः भवति, दुःखी भवति इति यदा ते उक्तवन्तः गोष्ठ्यां कालक्षेपगोष्ठ्यां कोऽपि एवं पृष्टवान् कदा भगवतः दुःखं, परिपूर्णस्य भगवतः कदा दुःखं भवेत्, तर्हि तच्च दुःखं दोषो भवति वा तत् कथं वयं गुणमिति वक्तुं शक्नुमः। तर्हि पराशरभट्टार्याः एवम् उत्तरं दत्तवन्तः, यद्यपि भगवान् वाप्तसमस्तकामः तथापि सः मनुष्याणां व्यसनं दृष्ट्वा सः अपि दुःखी दुःखितः भवति, न तत् दोषः तस्य सच गुणतरः इति। सगुण इव सगुणः एव तत् प्रमाणम् अपि भवति। श्रीमद्रामायणे अयोध्याकाण्डे यथा श्रीरामस्य तस्य गुणाः प्रकटीक्रियन्ते, तत्र मनुष्ये व्यसनेषु मनुष्याणाम् इति पद्यं भवति। यदा अन्येषां व्यसनं भवति तद्दृष्ट्वा रामः बहु दुःखितः भवति, व्यसनेषु मनुष्याणां वृषं भवति दुःखितः, उत्सवेषु च सर्वेषु इति एव परिदृश्यति। दुःखितः भवति भृशं, भृशं दुःखितः भवति मनुष्याणां व्यसनेषु, अहो एवं जातः तस्य इति भगवान् अपि दुःखितः भवति इति। तच्च दुःखं करुणया भवति न कर्मणा, अस्माकं दुःखं तु कर्मवशात्, भगवत तु स्वतन्त्रेण भवति तस्य सङ्कल्पः अथवा तस्य तत् स्वाभाविकं करुणया भवति इति तेषां तत्र वचनम्। अतः अस्माकम् आचार्याः प्रातस्मरणीयाः, एवम् अनुभूतवन्तः प्रतिविषयं यद्यत् सन्ति यद्यत् आसीत् श्रुतिस्मृति इतिहासपुराणेषु तत्सर्वमपि सद्भावेन भावपूर्वकम् अनुभूतवन्तः इति कारणात् ते सर्वेपि अस्माभिः प्रातः स्मरणीयाः इति उक्त्वा अद्यतन उपन्यासं समापयामि। अनन्तरं पश्यामः। श्रीमते गोदायै नमः, श्रीमते रामानुजाय नमः, श्रीमते निगमान्तमहादेशिकाय नमः।